ओम श्री हरिद्रा गणेश कवचम शृण्वच्यामि कवचम सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचम देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि सम्मोदो भ्रूयुगः पातु भूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नाशायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वचसि गणानां नायकः पातु बाह्युग्मं सदा मम विघ्नहर्ता च हृदुरे विघ्नहर्ता च लिंगते गणवक्त्रः कटिदेशो एकदन्तो नितम्बके लम्बोदरः सदा पातु गुहादेशे ममारुणा व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घन् गणाधिपा हरिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः या इदं प्रपटे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्मतप्रदं साक्षात् सर्वदुःखविमोचनं सर्वयापत्तिप्रशमनं सर्वशत्रुक्षयकरं ग्रहपीडा ज्वररोगा ये चान्ये गुहाकादयः पठनाद्-धारणादेवा नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सर्वपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हरिद्रस्य महादेवी विघ्नराजस्य भूतले किम् अन्यैरसदा अलापः यत्र आयुर्व्यर्थामियात् शृण्वच्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसंकटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि सम्मोदो भ्रूयुगः पातु भूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नाशायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वचसि गणानां नायकः पातु बाह्युग्मं सदा मम विघ्नहर्ता च हृदुरे विघ्नहर्ता च लिंगते गणवक्त्रः कटिदेशो एकदन्तो नितम्बके लम्बोदरः सदा पातु गुहादेशे ममारुणा व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घन् गणाधिपा हरिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः या इदं प्रपटे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्मतप्रदं साक्षात् सर्वदुःखविमोचनं सर्वयापत्तिप्रशमनं सर्वशत्रुक्षयकरं ग्रहपीडा ज्वररोगा ये चान्ये गुहाकादयः पठनाद्-धारणादेवा नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सर्वपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च
हरिद्रस्य महादेवी विघ्नराजस्य भूतले किम अन्य रसदा अलापय यत्र आयुर्व्यर्थामियात्। शृण्वच्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि सम्मोदो भ्रूयुगः पातु भूमध्ये च गणाधिपः। गडाक्रीडो नेत्रयुगं नाशायां गणनायका गडक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वचसि। गणानां नायकः पातु बाह्युग्मं सदा मम विघ्नहर्ता च हृदये विघ्नहर्ता च लिंगते। गणवक्त्रः कटिदेशो एकदन्तो नितम्बके लंबोदरः सदा पातु गुहादेशे ममारुणा। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घन् गणाधिपा। हरिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः या इदं प्रपटे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्मतप्रदं साक्षात् सर्वदुःखविमोचनं सर्वयापत्तिप्रशमनं सर्वशत्रुक्षयकरं। ग्रहपीडा ज्वररोगा ये चान्ये गुहाकादयः पठनाद्धारणादेवा नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हरिद्रस्य महादेवी विघ्नराजस्य भूतले किम अन्य रसदा अलापय यत्र आयुर्व्यर्थामियात्। शृण्वच्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि सम्मोदो भ्रूयुगः पातु भूमध्ये च गणाधिपः। गडाक्रीडो नेत्रयुगं नाशायां गणनायका गडक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वचसि। गणानां नायकः पातु बाह्युग्मं सदा मम विघ्नहर्ता च हृदये विघ्नहर्ता च लिंगते। गणवक्त्रः कटिदेशो एकदन्तो नितम्बके लंबोदरः सदा पातु गुहादेशे ममारुणा। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घन् गणाधिपा। हरिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः या इदं प्रपटे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्मतप्रदं साक्षात् सर्वदुःखविमोचनं सर्वयापत्तिप्रशमनं सर्वशत्रुक्षयकरं। ग्रहपीडा ज्वररोगा ये चान्ये गुहाकादयः पठनाद्धारणादेवा नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी
कवचम सुर्व पूजितम शमम नास्ति महेशानि त्रैलोक्ये कवचस्य च हरिद्रस्य महादेवी विघ्नराजस्य भूतले किम अन्यैरसदा अलापय यत्र आयुर्व्यर्थामियात्। शृण्वच्चामि कवचम सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचम देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि सम्मोदो भ्रूयुगः पातु भूमध्ये च गणाधिपः। गडाक्रीडो नेत्रयुगं नाशायां गणनायकः गडक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वचसि। गणानां नायकः पातु बाह्युग्मं सदा मम विघ्नहर्ता च हृदुरे विघ्नहर्ता च लिंगते। गणवक्त्रः कटिदेशो एकदन्तो नितम्बके लम्बोदरः सदा पातु गुहादेशे ममारुणा। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घन् गणाधिपा। हरिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः या इदं प्रपटे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्मतप्रदं साक्षात् सर्वदुःखविमोचनं सर्वयापत्तिप्रशमनं सर्वशत्रुक्षयकरं। ग्रहपीडा ज्वररोगा ये चान्ये गुहाकादयः पठनाद्धारणादेवा नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुर्वपूजितं शमं नास्ति महेशानि त्रैलोक्ये कवचस्य च हरिद्रस्य महादेवी विघ्नराजस्य भूतले किम अन्यैरसदा अलापय यत्र आयुर्व्यर्थामियात्। वचामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि सम्मोदो भ्रूयुगः पातु भूमध्ये च गणाधिपः। गडाक्रीडो नेत्रयुगं नाशायां गणनायकः गडक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वचसि। गणानां नायकः पातु बाह्युग्मं सदा मम विघ्नहर्ता च हृदुरे विघ्नहर्ता च लिंगते। गणवक्त्रः कटिदेशो एकदन्तो नितम्बके लम्बोदरः सदा पातु गुहादेशे ममारुणा। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घन् गणाधिपा। हरिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः या इदं प्रपटे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्मतप्रदं साक्षात् सर्वदुःखविमोचनं सर्वयापत्तिप्रशमनं सर्वशत्रुक्षयकरं। ग्रहपीडा ज्वररोगा ये चान्ये गुहाकादयः पठनाद्धारणादेवा
नाशमायन्ति तत्क्षणात्। धन धान्य करम देवी कवचम सुर्व पूजितम समम नास्ति महेशानि त्रैलोक्ये कवचस्य च। हरिद्रस्य महादेवी विघ्नराजस्य भूतले किम अन्य रसदा अलापय यत्र आयुर्व्यर्थामियात्। शृण्वच्चामि कवचम सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचम देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि सम्मोदो भ्रूयुगः पातु भूमध्ये च गणाधिपः। गडाक्रीडो नेत्रयुगं नाशायां गणनायकः गडक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वचसि। गणानां नायकः पातु बाह्युग्मं सदा मम विघ्नहर्ता च हृदये विघ्नहर्ता च लिंगते। गणवक्त्रः कटिदेशो एकदन्तो नितम्बके लंबोदरः सदा पातु गुहादेशे ममारुणा। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घन् गणाधिपः। हरिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः या इदं प्रपटे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्मतप्रदं साक्षात् सर्वदुःखविमोचनं सर्वयापत्तिप्रशमनं सर्वशत्रुक्षयकरं। ग्रहपीडा ज्वररोगा ये चान्ये गुहाकादयः पठनाद्धारणादेवा नाशमायन्ति तत्क्षणात्। धन धान्य करम देवी कवचम सुर्व पूजितम समम नास्ति महेशानि त्रैलोक्ये कवचस्य च। हरिद्रस्य महादेवी विघ्नराजस्य भूतले किम अन्य रसदा अलापय यत्र आयुर्व्यर्थामियात्। शृण्वच्चामि कवचम सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचम देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि सम्मोदो भ्रूयुगः पातु भूमध्ये च गणाधिपः। गडाक्रीडो नेत्रयुगं नाशायां गणनायकः गडक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वचसि। गणानां नायकः पातु बाह्युग्मं सदा मम विघ्नहर्ता च हृदये विघ्नहर्ता च लिंगते। गणवक्त्रः कटिदेशो एकदन्तो नितम्बके लंबोदरः सदा पातु गुहादेशे ममारुणा। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घन् गणाधिपः। हरिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः या इदं प्रपटे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्मतप्रदं साक्षात् सर्वदुःखविमोचनं सर्वयापत्तिप्रशमनं सर्वशत्रुक्षयकरं।
ग्रह पीड़ा ज्वरा रोगा ये चान्य गृह गुहाकादया पठनाद धारणा देवा नाशमायन्ति तत्क्षणात् धन धान्य करम देवी कवचम सुर्व पूजितम शमम नास्ति महेशानि त्रैलोक्ये कवचस्य च हरिद्रस्य महादेवी विघ्नराजस्य भूतले किम अन्य रसदा अलापय यत्र आयुर्व्यर्थामियात् शृण्वच्चामि कवचम सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचम देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि सम्मोदो भ्रूयुगः पातु भूमध्ये च गणाधिपः गडाक्रीडो नेत्रयुगं नाशायां गणनायका गडक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वचसि गणानां नायकः पातु बाह्युग्मं सदा मम विघ्नहर्ता च हृदुरे विघ्नहर्ता च लिंगते गणवक्त्रः कटिदेशो एकदन्तो नितम्बके लम्बोदरः सदा पातु गुहादेशे ममारुणा व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घन् गणाधिपा हरिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः या इदं प्रपटे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्मतप्रदं साक्षात् सर्वदुःखविमोचनं सर्वयापत्तिप्रशमनं सर्वशत्रुक्षयकरं ग्रहपीडा ज्वरा रोगा ये चान्ये गुहाकादयः पठनाद धारणा देवा नाशमायन्ति तत्क्षणात् धन धान्य करम देवी कवचम सुर्व पूजितम शमम नास्ति महेशानि त्रैलोक्ये कवचस्य च हरिद्रस्य महादेवी विघ्नराजस्य भूतले किम अन्य रसदा अलापय यत्र आयुर्व्यर्थामियात् शृण्वच्चामि कवचम सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचम देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि सम्मोदो भ्रूयुगः पातु भूमध्ये च गणाधिपः गडाक्रीडो नेत्रयुगं नाशायां गणनायका गडक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वचसि गणानां नायकः पातु बाह्युग्मं सदा मम विघ्नहर्ता च हृदुरे विघ्नहर्ता च लिंगते गणवक्त्रः कटिदेशो एकदन्तो नितम्बके लम्बोदरः सदा पातु गुहादेशे ममारुणा व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घन् गणाधिपा हरिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः या इदं प्रपटे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं
सर्वसम्मतप्रदं साक्षात् सर्वदुःखविमोचनं सर्वयापत्तिप्रशमनं सर्वशत्रुक्षयकरं ग्रहपीडा ज्वरारोगा ये चान्ये गुहाकादयः पठनाद्धारणादेवा नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हरिद्रस्य महादेवी विघ्नराजस्य भूतले किम् अन्यै रसदा अलापै यत्र आयुर्व्यर्थामियात्।